दशमस्कन्धः अथ षष्टितमोऽध्यायः 60th chapter. முதல்ல மாண்டு ஆரம்பிக்கிறோம். அதுக்கப்புறமா 34வது ஸ்லோகத்துல இருந்து கானடா ராகம் மாறும். ஸ்ரீ சுக உவாச்ச கரிகிச்சித் சுகமாசீனம் ஸ்வதல்பஸ்தம் ஜகத்குரும் பதிம் பரியச்சரத்வைஷ்மி வியஜனேன சகீ ஜனைः யஸ்த்வேதல்லீலயா விஸ்வம் सृजत्यति अवतीश्वरः सहि जातः स्वसेतूनां गोपीताय यदुष्वजः तस्मिन् अन्तर्गृहे ब्राजन् मुक्तादाम विलम्बिना विराजिते वितानेन दीपैः मणिमयैरपि मल्लिकादाम पुष्पैः द्विरेपकुलनादितैः जालरन्ध्रः प्रविष्टैश्च गोभिः चन्द्रमसोमलैः पारिजातवनामोद वायिनोद्यानशालीना धूपैः अगुरुजैराजन् जालरन्ध्र विनिर्गतैः पयर्तेन निभे शुभ्रे पर्यङ्के शिपूतमे उपदस्ते सुखासीनं जगतामीश्वरं पतिं बालव्यजनमादाय रत्नदण्डं सखीकरात् तेन विजयति देवी उपासान् चक्र ईश्वरम् सोपाच्युतं पुनयति मणिनूपुराभ्यां रेजे गुलीय वलय व्यजनाग्रहस्ता वस्त्रान्त गूढ कुच कुङ्कुम शोणहार भासानि दम्बहृदया च पराद्य काङ्क्ष्या तां रूपिणीं श्रियम् अनन्यगतिं निरीक्ष्य या लीलया तनोः अनुरूपरूपा प्रीतस्पयन् अलक कुण्डल निष्ककण्ठ वक्त्रोल्लसत् स्मित सुधाम् हरिः आबभाषे श्री भगवानुवाच राजपुत्रीप्सिता भूपैः लोकपाल विभूतिभिः महानुभावैः श्रीमद्भिः रूपौदार्य बलोर्जितैः तान् प्राप्तानर्तिनो हित्वा चैद्यादीन् स्मरदुर्मदान् दत्ता भ्रात्रा सुमित्रा च कस्मानो ववृषे समान् राजभ्यो बिभ्यतः सुभ्रूः समुद्रं शरणं गताः बलवद्भिः कृतद्वेषान् प्रायः त्यक्तन् नृपासनान् अस्पष्टवर्त्मना पुंसाम् अलोकपतमीयुषाम् आस्थिता पदवीं सुभ्रूः प्रायः सीदन्ति योषितः निष्किञ्जना वयं शश्वत् निष्किञ्चन जनप्रियाः तस्मात् प्रायेण न ह्याड्या मां भजन्ति सुमध्यमे ययोरात्मसमं निमित्तं जन्मैश्वर्या कृतिर्भवः तयोर्विवाहो मैत्री च न उत्तमा न अधमो क्वचित् वैदर्भ्ये तदविज्ञाय त्वया दीर्घसमीक्षया वृता वयं गुणैर्हीना भिक्षुभिः श्लाघिता मुदा अतात्मनोऽनुरूपं वै भजस्व क्षत्रियर्षभम् येन त्वम् आशिषस्त्वप्त्या इहा मुत्रजलप्स्यसे चैद्यशाल्वजरासन्ध्यादन्तमुत्रादयो नृपागा मम द्विषन्ति वामोरुर्पी चापि तवाग्रजः तेषां वीर्यमदान्धानां तृप्तानां स्मयनुत्तये आनीतासि मया भद्रे तेजो अपहरता सताम् उदासीना वयं नूनं न स्त्रियपत्यार्थकामुकाः स्महे पूर्णा देहयो ज्योतिरक्रियाः श्रीशुकोवाच एतावदुक्त्वा भगवान् आत्मानं लभामिव मन्यमानाम् अविश्लेषात् तद्दर्पज्ञ उपारमत इति त्रिलोके शपथेः तदात्मनः प्रियस्य देवी अश्रुतपूर्वमप्रियम् आश्रित्य भीता हृदि जातवेपतुः चिन्तां दुरन्तां रुदति जगामः पदा सुजातेन नखारुणश्रिया पुवं लिखन्ति अश्रुभिः अञ्जनासितैः आसिञ्चति कुङ्कुमरूषितौ स्तनो तस्थो अधो मुक्यति दुःखरुद्धवाक् तस्यासु दुःखभयशोकविनष्टबुद्धेः हस्ताश्लदत् वलयतो व्यजनं पपात् देहश्च विक्लवधियः सकसैव मुख्यन् रम्भेव वायुविगता प्रविकीर्य केशान् तद्दृष्ट्वा भगवान् कृष्णः प्रियायाः प्रेमबन्धनं हास्य प्रौढिम् अजानन्त्याः करुणहासोऽन्वकम्पत पर्यङ्कादवरुह्याशु तामुत्थाप्य चतुर्भुजः
केशान् समुख्य तद्वक्त्रम् प्रामृजत् पद्मपाणिना प्रमृज्यास्त्रुकले नेत्रे तनूचोपहतौ शुचा आसृष्य बाहुना राजन् अनन्य विषयां सते सात्वयामास सान्तज्ञः कृपया कृपणा प्रभुः हास्य प्रौढि भ्रमचित्ता अतदर्घां सदां गतिः श्री भगवानुवाच मामा वैदर्भ्य सूर्येदा जाने त्वामत्परायणा तद्वच श्रोतुकामेन श्वेल्याचरितमङ्गने मुकञ्च प्रेम सम्भ्रम स्फुरितादरमीक्षितुं कटाक्षेप अरुणाभागं सुन्दर भ्रुकुटी ततम् अयं हि परमो लाभो गृहेषु गृहमेधिनां यन्नमैः नीयते यामः प्रियया भीरुभामिनी श्रीशुको उवाच सैवं भगवता राजन् वैदर्भीपरि सांस्पिता ज्ञात्वा तत्परिहासोक्तिं प्रियत्याग वयं जहो बभाषर्षभं पुंसा वीक्षन्ते भगवन्मुखं सव्रीडः सरुचिरस्निग्धा पाङ्गेन भारत रुक्मिण्युवाच नन्वेमते तत् नन्वेवमेतदरविन्दविलोचनाः यद्वै भवान् भगवतः असदृशी विभूम्नः क्वस्वे महिम्नि अभिरतो भगवान् त्रदीशः क्वाहं गुणप्रकृतिः अज्ञगृहीतपाया सत्यं भयादिव गुणेभ्य उरुक्रमान्तः शेते समुद्र उपलम्भन मात्र आत्मा नित्यं कदिन्द्रियगणैः कृतविग्रहस्त्वं त्वत्सेवकै नृपपदं विदुतं तमोदं त्वत्पादपद्ममकरन्दजुषा मुनीना पद्मास्फुटं नृपशुभल्ननु दुर्विभाव्यं यस्मादलौकिकमिवेहितम् ईश्वरस्य भूमन्तवेहितमतो अनुगे भवतं निष्किञ्चनो ननुभवानयतोऽस्ति किञ्चित् यस्मै बलिं बलिभुजोऽपि हरन्त्यजाध्याः नत्वा विदन्त्य सुतृपो अन्तकमाड्यतान्धाः श्रेष्ठो भवान् बलिभुजामपि तेऽपि तुभ्यं त्वं वै समस्तपुरुषार्थमयः फलात्मा यद्वाञ्छया सुमतयो विसृजन्ति कृत्स्नं तेषां विभो समुचितो भवतः समाजः पुंसस्त्रियाश्च रतयो सुखदुःखनोर्न त्वं यस्तदण्डमुनिभिः गतितानुभाव आत्मात्पदश्च जगतामिति मे वृतोऽसि हित्वा भवद्ध्रुव उदीरितकालवेग दुस्ताशिशो अब्जभवानकपतीन् कुतोऽन्ये जाढ्यं वचस्तव गदाग्रजयस्तु भूपान् विद्राव्य शाङ्गनिनदेन च जहर्तमां त्वं सिंहो यथा स्वबलिनीश पशून् स्वभागं तेभ्यो भयाद्यत् उदतिं शरणं प्रपन्नः यद्वाञ्छया नृपशिखामनयोऽङ्गवैन्यजायन्तनाकुशगयादय ऐकपत्यं राज्यं विसृज्य विविशुः वनम् अम्बुजाक्षा सीदन्ति ते अनुपदवीं नैहास्तिताः किं कान्यं श्रयेत तव पादसरोजगन्धम् आघ्राय सन्मुखरितं जनतापवर्गम् लक्ष्म्यालयं तु अभिगणय्य गुणालयस्य मर्त्या सदोरुभयमर्थ विविक्त दृष्टिः तन्त्वानुरूपमभजं जगतामधीशम् आत्मानमत्र च परत्र च कामपूरं स्यान्मे तवाङ्गृहे अरणं श्रुतिभिः भ्रमन्त्या यो वै भजन्तमुपयात्य नृतापवर्गः तस्यास्युः अच्युत नृपा भवतोपदिष्टाः श्रीणां गृहेषु खरगोष्वबिडालभृत्याः यत्कर्णमूलमरिकर्षण नोपयायायुष्मत्कथामृडविरिञ्च सभासु गीता त्वक्ष्मश्रु रोमरखकेशपिनद्दमन्तमांसास्ति रक्तकृमिविट् कफपित्तवातं जीवच्छवं भजति कान्तमतिर्विमूढा या ते पदाब्जमकरन्दमजिघृति स्त्रिये हस्तम्बुजाक्षममते चरणानुराग आत्मन्रतस्य महिषा
अनतिरिक्त दिष्टे यर्यस्य वृद्धय उपातरत्वार ज्योतिमात्रो माम् ईक्षसे तदुघनः परमानुकम्पा नैवालीकमहं मन्ये वचस्ते मधुसूदन बायाइव हि प्रायः कन्यायास्यादृति क्वचित् व्यूढायाश्चापि पुंसल्या मनोभ्येत्किरवं नवम् उदो सतीं न विप्रियात् ता बिभ्रद् उभयच्युतः श्रीभगवानुवाच साध्वीयेतत् श्रोतुकामैः त्वं राजपुत्री प्रलम्बिता मयोदितं यदन्वात् सर्वं तत् सत्यमेव हि यान्यान् कामयसे कामान् मय्यकामायमानिन्ये सन्ति हि एकान्तभक्तायाः तव कल्याणि नित्यला उपलब्धं पति प्रेम पातिव्रत्यं च ते नघे यद्वाक्यैः चाल्यमानाय न धीर्मय्यपकर्षिता हेमा भजन्ति दाम्पत्ये तपसा वृतचर्यया कामात्मानोपवर्गेशं मोहिता मम मायया मां प्राप्य मानिन्यपवर्गसम्पदं वाञ्छन्ति ये सम्पदयेव तत्पतिं ते मन्दभाग्या निरयेऽपि ये नृणाम् मात्रात्मकत्वा निरयस्तु संगमः दिश्या गृहेश्वर्य सकृन्मयि त्वया कृता मृत्तिः भवमोचनी कलैः सुदुष्करासौ सुतरां दुराशिषो यसुम्बरायानि कृतिजुषः स्त्रियाः नत्वा ऋषि प्रणयिनीं गृहिणीं गृहेषु पश्यामि मानिन्यया स्वविवाहकाले प्राप्ता नृपान् अवगणय्य रहो हरो मे प्रस्थापितो द्विज उपश्रुत सत्कथस्य भ्रातुर्विरूपकरणं युधि निर्जितस्य प्रोद्वाह पर्वणि च तद् वदम् अक्षगोट्या दुःखं समुक्षम् असहोस्पदयोगभीत्या नैवाब्रवी किमपि तेन वयं जितास्ते दूतस्त्वयात्मलभेन सुविक्तमन्त्रः प्रस्थापितो मयि चिरायति शून्यमेतत् मत्वा जिघास इदमङ्गमनन्ययोग्यम् तिष्ठेत तत्त्वयि वयं प्रतिनन्दयामः श्रीशुकोवाच एवं सौहृद संलापैः भगवान् जगदीश्वरः स्वरतो रमया रेमे नरलोकं विडम्बयन् तथान्यासाम् अपि विभुः गृहेषु गृहवानिव आस्थितो गृहमेधीयान् धर्मालोक गुरुर्हरिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णरुक्मिणी संवादो नाम षष्टितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।